श्रीगणेशाय नमः। अथ श्री शनि स्तोत्रम् विनियोगः। अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः, शनैश्चरो देवता, त्रिष्टुप् छन्दः, शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच। कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माषगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधा ऋग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। शनिदेवाय नमः। अथ श्री राहु स्तोत्रम् विनियोगः। ॐ अस्य श्री राहुस्तोत्र महामन्त्रस्य वामदेव ऋषिः, अनुष्टुप् छन्दः, राहुर्देवता, राहुप्रसाद सिद्ध्यर्थे जपे विनियोगः। काश्यप उवाच। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगेशस्तीक्ष्णद्रंष्ट्रः क्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां सीसजां माससुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वहनिमादाय दूर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावद् अष्टोत्तरं शतम्। हुत्वैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहो करालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन वरदायक गरलातिगरालास्य गदान्मे नाशयाखिलान्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्नो जायते भीतिः महारोगस्य का कथा। सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः। आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः। श्री राहुदेवाय नमः। अथ श्री केतु स्तोत्रं विनियोगः। ॐ अस्य श्री केतुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः केतुर्देवता केतुप्रसाद सिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्थधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं। केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात्तस्य सौख्यदः। वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत्। केतुदेवाय नमः। अथ श्री हनुमत् स्तोत्रं विनियोगः। अस्य श्री हनुमत् स्तोत्रमहामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः हनुमान् देवता मम शत्रुमुख स्तंभनार्थे सर्वकार्यसिद्ध्यर्थे च जपे विनियोगः। ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजन मुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मात् आगतोत्पात नाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापह तापत्रयस्य संहारिन् आञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयेऽग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः। राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवं विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। श्री हनुमद्देवाय नमः। अथ श्री शनि स्तोत्रम् विनियोगः। अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः, शनैश्चरो देवता, त्रिष्टुप् छन्दः, शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच। कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माषगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी। एकस्त्रिधा ऋग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। शनिदेवाय नमः। अथ श्री राहु स्तोत्रं विनियोगः। ॐ अस्य श्री राहुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसाद सिद्ध्यर्थे जपे विनियोगः। काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगेशस्तीक्ष्णद्रंष्ट्रः क्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां सीसजां माससुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वहनिमादाय दूर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावद् अष्टोत्तरं शतम्। हुत्वैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहो करालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन वरदायक गरलातिगरालास्य गदान्मे नाशयाखिलान्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्नो जायते भीतिः महारोगस्य का कथा। सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः। आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरतिप्रसन्नाः। श्री राहुदेवाय नमः। अथ श्री केतु स्तोत्रं विनियोगः। ॐ अस्य श्री केतुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः केतुर्देवता। केतुप्रसाद सिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः। द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्थधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं। केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः। वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत्। केतुदेवाय नमः। अथ श्री हनुमत् स्तोत्रं विनियोगः। अस्य श्री हनुमत् स्तोत्रमहामन्त्रस्य विभीषण ऋषिः, अनुष्टुप् छन्दः, हनुमान् देवता, मम शत्रुमुख स्तंभनार्थे सर्वकार्यसिद्ध्यर्थे च जपे विनियोगः। ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावली कुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजन मुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मात् आगतोत्पात नाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापह तापत्रयस्य संहारिन् आञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयेऽग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः। राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवं विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। श्री हनुमद्देवाय नमः। अथ श्री शनि स्तोत्रम् विनियोगः। अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः, शनैश्चरो देवता, त्रिष्टुप् छन्दः, शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच। कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माषगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधा ऋग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। शनिदेवाय नमः। अथ श्री राहु स्तोत्रम् विनियोगः। ॐ अस्य श्री राहुस्तोत्र महामन्त्रस्य वामदेव ऋषिः, अनुष्टुप् छन्दः, राहुर्देवता, राहुप्रसाद सिद्ध्यर्थे जपे विनियोगः। काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगेशस्तीक्ष्णद्रंष्ट्रः क्रूरकर्मा ग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां सीसजां माससुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वहनिमादाय दूर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावद् अष्टोत्तरं शतम्। हुत्वैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहो करालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन वरदायक गरलातिगरालास्य गदान्मे नाशयाखिलान्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्नो जायते भीतिः महारोगस्य का कथा। सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः। आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरतिप्रसन्नाः। श्री राहुदेवाय नमः। अथ श्री केतु स्तोत्रं विनियोगः। ॐ अस्य श्री केतुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः केतुर्देवता केतुप्रसाद सिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः। द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्थधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ। केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं। केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात्तस्य सौख्यदः। वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद्भयं भवेत्। केतुदेवाय नमः। अथ श्री हनुमत् स्तोत्रं विनियोगः। अस्य श्री हनुमत् स्तोत्रमहामन्त्रस्य विभीषण ऋषिः, अनुष्टुप् छन्दः, हनुमान् देवता, मम शत्रुमुख स्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे च जपे विनियोगः। ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजन मुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मात् आगतोत्पात नाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापह तापत्रयस्य संहारिन् आञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयेऽग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः। राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवं विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। श्री हनुमद्देवाय नमः। अथ श्री शनि स्तोत्रं विनियोगः। अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः, शनैश्चरो देवता, त्रिष्टुप् छन्दः, शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच। कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माषगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधा ऋग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। शनिदेवाय नमः। अथ श्री राहु स्तोत्रं विनियोगः। ॐ अस्य श्री राहुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसाद सिद्ध्यर्थे जपे विनियोगः। काश्यप उवाच। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगेशस्तीक्ष्णद्रंष्ट्रः क्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां सीसजां माससुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वहनिमादाय दूर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावद् अष्टोत्तरं शतम्। हुत्वैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहो करालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन वरदायक गरलातिगरालास्य गदान्मे नाशयाखिलान्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्नो जायते भीतिः महारोगस्य का कथा। सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः। आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरति प्रसन्नाः। श्री राहुदेवाय नमः। अथ श्री केतु स्तोत्रं विनियोगः। ॐ अस्य श्री केतुस्तोत्र महामन्त्रस्य वामदेव ऋषिः, अनुष्टुप् छन्दः, केतुर्देवता, केतुप्रसाद सिद्ध्यर्थे जपे विनियोगः। गौतम उवाच। मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच। शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्थधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं। केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात्तस्य सौख्यदः। वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद्भयं भवेत्। केतुदेवाय नमः। अथ श्री हनुमत् स्तोत्रं विनियोगः। अस्य श्री हनुमत् स्तोत्रमहामन्त्रस्य विभीषण ऋषिः, अनुष्टुप् छन्दः, हनुमान् देवता, मम शत्रुमुख स्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे च जपे विनियोगः। ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलं। बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजन मुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मात् आगतोत्पात नाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापह तापत्रयस्य संहारिन् आञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयेऽग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः। राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवं विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। श्री हनुमद्देवाय नमः। अथ श्री शनि स्तोत्रम् विनियोगः। अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः, शनैश्चरो देवता, त्रिष्टुप् छन्दः, शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच। कोळोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माषगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाति। तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी। एकस्त्रिधा ऋग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। शनिदेवाय नमः। अथ श्री राहु स्तोत्रं विनियोगः। ॐ अस्य श्री राहुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसाद सिद्ध्यर्थे जपे विनियोगः। काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगेशस्तीक्ष्णद्रंष्ट्रः क्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां सीसजां माससुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वहनिमादाय दूर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावद् अष्टोत्तरं शतम्। हुत्वैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहो करालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन वरदायक गरलातिगरालास्य गदान्मे नाशयाखिलान्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्नो जायते भीतिः महारोगस्य का कथा। सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः। आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरतिप्रसन्नाः। श्री राहुदेवाय नमः। अथ श्री केतु स्तोत्रं विनियोगः। ॐ अस्य श्री केतुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः केतुर्देवता केतुप्रसाद सिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि। स्तोत्रमेतदनुत्तमं गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्थधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं। केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात्तस्य सौख्यदः। वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद्भयं भवेत्। केतुदेवाय नमः। अथ श्री हनुमत् स्तोत्रं विनियोगः। अस्य श्री हनुमत् स्तोत्रमहामन्त्रस्य विभीषण ऋषिः, अनुष्टुप् छन्दः, हनुमान् देवता, मम शत्रुमुख स्तंभनार्थे सर्वकार्यसिद्ध्यर्थे च जपे विनियोगः। ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजन मुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मात् आगतोत्पात नाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापह तापत्रयस्य संहारिन् आञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभयेऽग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः। राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवं। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। श्री हनुमद्देवाय नमः।